നവഗ്രഹഋഷിസുപ്രഭാതം ബ്രഹ്മ മുരാരീ ത്ര്രിപുരാന്ധകാരീ ഭാശശീ ഭൂമിസുതോ ബുധുശ്ചുക്ശ്ശ നിരാഹുകേതവന്തു മമ സുപ്രഭാതം ഭൃഗു വശിഷ്ട്രതുരംഗിരശ मनुपुलस्त्यापुलहश्च गौतमः रैभ्यो मरीचिच्यवनश्च दक्षः कुर्वन्तु सर्वे मम सुप्रभातम् सनत्कुमारः सनगः सनन्दनः सनातनोऽभ्या सुरिपिङ्गलाभ्यां सप्तस्वरा सप्तरसातलानि कुर्वन्तु सर्वे मम सुप्रभादम् सप्तार्णवासप्तकुरा जनाश्च सप्तर्षयोद्योभवनानि सप्तः भूरादि कृत्वा भुवनानि सप्तः कुर्वन्तु सर्वे मम सुप्रभातम् तृतीयसगन्धा सरसा तथापः स्पर्शश्च वायुज्ज्वलितं च तेजः नभश्च शब्दम् अहता सहैव कुर्वन्तु सर्वे मम सुप्रभातम् कस्य पुत्रिर्भरद्वाजो विश्वामित्रोऽधौमः जमदग्नीवसिष्ठश्च तप्तैरे ऋषयस्मृता इति श्रीनवग्रहऋषिसुप्रभातं सम्पूर्णम्